इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। भारतीय नाविक समुदायस्य कल्याणं सुरक्षाञ्च भारतस्य उच्च प्राथमिकता अस्ति इति अद्य सर्वकारः पुनरुद्घाटयत्। भारतप्रशासनं चलदूरवाणी निर्माण MPMS इत्यस्याः 500,260,000,000 योजनायाः उद्घाटनम् अकरोत्। केन्द्रीय गृहमन्त्री अमित शाहः अद्य पश्चिमबंगालस्य सिलीगुड़ीनगरे सशस्त्रसीमाबलस्य मुख्यालये प्रायः 69,100,000,000 अनेकानां परियोजनानाम् उद्घाटनं शिलान्यासञ्च कृतवान्। पुणेनगरे आयोजितस्य 12 ब्रिक्स सम्प्रेषण मन्त्रिणां सभायां दूरसञ्चार सूचना सञ्चार तन्त्रज्ञानक्षेत्रादिषु सहकारं प्रगाढीकर्तुं भारत ब्राजील देशौ सन्धिपत्रे हस्ताक्षरं कृतवन्तौ। ईरानदेशः स्वदेशं विरुध्य दत्तान् आर्थिकप्रतिबन्धान् निराकर्तुम् उक्तवान् यत् एतादृश्यः विफलनीतयः ईरानजनेषु अधिकां शत्रुतां जनयिष्यन्तीति। अपि च भारतस्य काचल ढोचक नाम्नी द्वन्द्वयुद्धक्रीडिका क्रमशः द्वितीयवारम् अन्तः 20-वर्षीयाणां महिलानां विश्वद्वन्द्वयुद्धस्पर्धायां स्वर्णपदकं प्राप्तवती। अथ वार्ताः विस्तरेण। भारतीय नाविक समुदायस्य कल्याणं सुरक्षाञ्च भारतस्य उच्च प्राथमिकता अस्तीति अद्य भारतसर्वकारः पुनरुद्घाटयत्। नवदेहल्यां प्रसारमाध्यमान् सम्बोधयन् विदेशमन्त्रालयस्य प्रवक्ता रणधीर जयसवालः अवदत् यत् भारतं पश्चिम एशियायाः विकासान् निकटतया निरीक्षमाणम् अस्तीति। विदेशीय ध्वजयुक्तयोः नौकयोः घटनायाः विषये कथयन् जयसवालः अवदत् यत् सर्वे 22 नाविकाः सुरक्षिताः सन्ति। तेषां सुरक्षायै कल्याणाय च विषयेऽस्मिन् सम्बद्धैः अधिकारिभिः सह सर्वकारः सम्पर्कं कुर्वन् अस्तीति। सेनाध्यक्षस्य जनरल धीरज सेठ इत्यस्य नेपालयात्रायाः विषये प्रवक्ता अवदत् यत् तस्य भ्रमणकाले सेनाप्रमुखाय मानद जनरल पदं प्रदत्तम् आसीदिति। सः अवोचत् यत् एतद्वयोः देशयोः सशस्त्रसेनायाः च मध्ये दीर्घकालिकं मैत्रीं प्रतिबिम्बयतीति। विदेशमन्त्रालयस्य सचिवस्य श्रीप्रिया रङ्गनाथन् इत्यस्याः फिलिस्तीनदेशयात्रायाः विषये विदेशमन्त्रालयस्य प्रवक्ता अवदत् यत् तस्याः यात्रायाः समये सा तत्रत्याय दृढविकासाय सहभागी भवितुं भारतस्य प्रतिबद्धतां प्रकटितवतीति। सः इत्यपि अवदत् यत् सचिवः फिलिस्तीनदेशस्य जनानां स्वास्थ्यस्य आवश्यकतायै जीवनरक्षक औषधान्यपि समर्पितवतीति। सूचना प्रौद्योगिकी केन्द्रीय मंत्री अश्विनी वैष्णवः अद्य चलदूरवाणी निर्माण योजनायाः MPMS इत्यस्याः उद्घाटनम् अकरोत्। केन्द्रीय मन्त्रिमण्डलेन गतमासे 500,260,000,000 व्ययविनियोगेन सह एषा योजना अङ्गीकृता आसीत्। केन्द्रीय गृहमन्त्री अमित शाहः अद्य पश्चिमबंगालस्य सिलीगुड़ीनगरे सशस्त्रसीमाबलस्य मुख्यालये प्रायः 69,100,000,000 अनेकानां परियोजनानाम् उद्घाटनं शिलान्यासञ्च कृतवान्। समारोहानन्तरं कार्मिकान् सम्बोधयन् गृहमन्त्री अवदत् यत् यदा भाजपसर्वकारः केन्द्रे सत्तां प्राप्नोत् सीमासुरक्षार्थम् उत्तरदायिनां कर्मचारिणां कल्याणाय सर्वोच्च प्राथमिकता तदा दत्तास्तीति। सः अधोरेखितवान् यत् SSB इति बलं नेपाल भूटान इत्यादिभिः देशैः सह मुक्तसीमायाः रक्षणस्य समाह्वानपूर्णं कार्यं निर्वहतीति। एतत् कठिनतमेषु कर्तव्येषु अन्यतमम् इति सः उक्तवान्। अपि च सः उल्लिखत् यत् सिलीगुड़ी मार्गस्य महत्त्वम् अवगन्तुं केन्द्रसर्वकारेण अस्मिन् प्रदेशे निरीक्षणं प्रवर्धितम् अस्तीति। सरकार के गठन के 45 दिन के भीतर 1129 एकड़ भूमि BSF और SSB के लिए शुभेंदु जी ने दे दिया। कुछ 29 एकड़ बाकी बचा है। मित्रों, ये तत्परता जो है वो भारतीय जनता पार्टी के मुख्यमंत्री नाते नहीं है,
उनको मालूम है जब तक घुसपैठ नहीं रोकती ना पश्चिम बंगाल सुरक्षित रह सकता है ना भारत सुरक्षित रह सकता है। और घुसपैठ रोकने की पूर्व शर्त है कि सीमा पर बाढ़ को पूरा लगा दिया जाए। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। अद्य दूरसञ्चार सूचनासञ्चार तन्त्रज्ञानक्षेत्रादिषु सहकारं प्रगाढीकर्तुं भारत ब्राजील देशौ सहमतिपत्रेषु हस्ताक्षराणि अकुरुताम्। सामाजिक प्रसारमाध्यमे दूरसञ्चार विभागः अवदत् यत् एषा सन्धिः डिजिटल नवान्वेषणस्य प्रगत्या सह डिजिटल आधारिक संरचनायाः सुदृढीकरणञ्च करिष्यतीति। उदयोन्मुख प्रौद्योगिकीनां सहकारञ्च वर्धयिष्यत्यपि। पुणेनगरे आयोजितस्य 12 ब्रिक्स सम्प्रेषण मन्त्रिणां सभां निकषा केन्द्रीय सम्प्रेषण मन्त्रिणा ज्योतिरादित्य माधव सिन्धिया इत्यनेन ब्राजीलदेशस्य सम्प्रेषण मन्त्रिणा फेडरिको डी सिक्विरा फिल्हो वर्येण च सन्धिपत्रेषु हस्ताक्षराणि कृतानि। आयोजनस्यास्य अध्यक्षः केन्द्रीय सम्प्रेषण मन्त्री ज्योतिरादित्य सिन्धिया स्वस्य प्रारम्भिकभाषणे भारतस्य भविष्यस्य विषये दृष्टिं निरूपयन् उक्तवान् यत् प्रधानमन्त्री नरेन्द्रमोदीवर्यस्य डिजिटल इण्डिया इत्यभियानं प्रति प्रतिबद्धतया मार्गदर्शितं स्थितिस्थापकं विश्वसनीयं नवान्वेषणं सशक्तिभूतं सर्वसमावेशयुतं च भवतीति भारतस्य दृष्टिकोणम् अधोरेखितवान्। Over the past decade, BRICS has emerged. पिछले एक दशक में ब्रिक्स उभरती हुई अर्थव्यवस्थाओं के बीच सहयोग के एक प्रमुख मंच के रूप में उभरा है, जो लगभग आधी मानवता और प्रतिभा तथा नवाचार के अपार भंडार का प्रतिनिधित्व करता है। अब हमारा ध्यान संस्थाओं के निर्माण से आगे बढ़कर सहयोगात्मक पहलों को लागू करने की ओर विकसित होना चाहिए। Implementing collaborative initiatives. ईरान देशस्य विदेशमन्त्री श्री अब्बास अरागची इत्येषः स्वदेशं विरुध्य दत्तान् आर्थिकप्रतिबन्धान् निराकुर्वन् उक्तवान् यत् एतादृश्यः विफलनीतयः ईरानजनेषु अधिकां शत्रुतां जनयिष्यन्तीति, अधिकां विफलताम् अपि आनेष्यन्तीति च। अरागची इत्यस्य इमां टिप्पणीं ट्रम्पेन ईरान विरुद्धं कठोर आर्थिकपदक्षेपोत्थापनरूपेण स्वीकृतम्। सर्वोच्च न्यायालयेन अद्य स्वस्य 25-2000 मे मासिकनिर्णये परिवर्तनं कृत्वा प्रवेशस्तरीय न्यायिकसेवापरीक्षासु भागं ग्रहीतुं विधिस्नातकानां कृते पूर्वतनस्य अनिवार्य 3 वर्षीय विधि अभ्यासस्य आवश्यकतां 1 वर्षं यावत् न्यूनीकृतमस्ति। झारखंड उच्च न्यायालयेन JSSCCGL अथ CDPO परीक्षाभ्यः नियुक्तिनिरसनस्य राज्यसर्वकारस्य आदेशस्य विषये अन्तरिमस्थगनम् अस्थापितमस्ति। याचकाः न्यायालयस्य पुरतः तर्कं कृतवन्तः यत् विज्ञापनानि नियुक्तयश्च आकस्मिकरूपेण निरसनात्मक सर्वकारस्य निर्णयः विहितनियमानाम् अनुरूपः नासीदिति। औषध विभाग सचिवः मनोज जोशी अद्य चिकित्सा उपकरणम् उद्यमम् आग्रहयत् यत् भारतस्य विनियामक संरचनायाः निर्माणे बृहत्तरं निवेशं प्रदातव्यमिति। नवदेहल्यां CII ग्लोबल मेडटेक इत्याख्यं शिखर सम्मेलनं सम्बोधयन् श्री जोशीवर्यः अवदत् यत् विनियामक चर्चासु उद्योगस्य सहभागिता सम्प्रति परिमिता अस्तीति। वाणिज्य उद्योग मंत्री पीयूष गोयलः सिंगापुरदेशेन सह समग्र एशिया खण्डेन सह आर्थिक सहयोगं प्रगाढीकर्तुं व्यवसायस्तरे परस्पर सहयोगं दृढीकर्तुं च भारतदेशस्य प्रतिबद्धतायाः विषये बलं दत्तवान्। तेन प्रधानमन्त्री नरेन्द्रमोदी महोदयस्य नेतृत्वे ईज ऑफ डूइंग बिजनेस इति व्यवस्थायाः सुदृढीकरणाय सर्वकारस्य प्रयत्नाः च प्रकाशिताः। भारत ऋतुविज्ञान विभागः अद्य पूर्व मध्यप्रदेशे अत्यधिक वर्षायै नारंगवर्णीयां सञ्चेतनां प्रख्यापितवान्। अन्ते क्रीडावार्तासु भारतस्य काचल ढोचक नाम्नी द्वन्द्वयुद्ध क्रीडिका क्रमशः द्वितीयवारम् अन्तः 20 वर्षीयाणां महिलानां विश्व द्वन्द्वयुद्ध स्पर्धायां स्वर्णपदकं प्राप्तवती। सा निर्णायकद्वन्द्वे चीनदेशीयां जिंगरू सन नाम्नी क्रीडिकां 7-0 अंकैः पराजितवती इति वार्ताः।